श्रीयकान्ताय कल्याण निधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी सविभ्रमालोक शुभ्रो विभ्रमचक्षुषे चक्षुषे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटाद्रिशृङ्गाङ्गमङ्गलाभरणाङ्ग्रये मङ्गलानां निवासाय श्रीनिवासाय मङ्गलम्। सर्वावयवसौन्दर्य सम्पदा सर्वचेतसां सदा सम्मोहनायस्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवध्याय सत्यानन्दचिदात्मने सर्वान्तरात्मने श्रीमद् वेङ्कटेशाय मङ्गलम्। स्वतसर्वविदे सर्वशक्तये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्राह्मणे पूर्ण कामाय परमात्मने प्रयुञ्जे परतत्त्वाय वेङ्कटेशाय मङ्गलम्। अकालतत्त्वमशान्तमात्मनामनुपश्यताम् अतृप्त्यमृतरूपाय वेङ्कटेशाय मङ्गलम्। प्रायः स्वचरणौ पूषां शरणक्येन पाणिना कृपयादिशते श्रीमद् वेङ्कटेशाय मङ्गलम्। दयामृततरङ्गिण्यास्तरङ्गैरिव शीतलैः अपाङ्गै सिञ्चते विश्वं वेङ्कटेशाय मङ्गलम्। अस्त्रभूषाम्बरहेतिनां सुषमावहमूर्तये सर्वातिशमानायास्तु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ताय स्वामी पुष्करणीतटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दरजा मातृमुनिमानसवासिने सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनपरे मदाचार्य पुरोगमः सर्वे च पूर्वाचार्ये सत्कृताय सुमङ्गलम् सत्कृताय सुमङ्गलम्।